Static methods इति विषयकस्य spoken tutorial प्रति स्वागतम्। पाठेस्मिन् वयम् static methods नामाकिम् तथा static methods इत्यस्य define करणम् कथम्। Instance methods तथा static methods अनयोः भेदः अपि च static methods इत्यस्य विनियोगः इत्येतान् विषयान् ज्ञास्यामः। वयमत्र Ubuntu 14.04, JDK 1.7 तथा Eclipse 4.3.1 च उपयुञ्ज्महे। पाठस्यास्य अनुसरणाय भवद्भ्यः जावा तथा एक्लिप्स IDE अनयोः ज्ञानं स्यात्। भवन्तः जावा मध्ये इन्स्टेन्स वेरिएबल्स मेथड्स अपि च स्टैटिक वेरिएबल्स एतेषां ज्ञानमपि प्राप्तवन्तः स्युः। न चेत् तत्सम्बद्ध जावा पाठार्थं अधस्तन लिंक पश्यन्तु। एकं स्टैटिक मेथड इतीदमेकं मेथड वर्तते यत् सम्पूर्णाया क्लास इत्यस्मै सम्बद्धं वर्तते। इदं क्लास मेथड इत्यपि कथ्यते तथेदं स्टैटिक कीवर्ड द्वारा डिक्लेयर जायते। स्टैटिक मेथड्स इति माने स्टैटिक वेरिएबल्स इत्येतेषां निर्वहणाय उपयुज्यते। वयम् अधुना एक्लिप्स गत्वा स्टैटिक मेथड डेमो नाम्नः प्रोजेक्ट रचयाम। प्रकल्पे वयम् स्टैटिक मेथड्स इत्येतेषां विनियोग प्रदर्शनाय आवश्यकानि क्लासेस रचयाम। वयम् स्टूडेंट एनरोल नाम्नः क्लास रचयाम। वयम् अधुना उदाहरणे सह स्टैटिक मेथड्स इत्यस्य विनियोगं जानाम। उदाहरणं स्टैटिक वेरिएबल पाठे यथोक्तं तद्वत् वर्तते। अत्र वयम् पुनः स्टूडेंट एनरोल क्लास इत्यस्य प्रातिनिध्यं कुर्मः। स्मर्यतां यत् नेम तथा आईडी इति द्वे वेरिएबल्स इत्यनयोः निर्वहणं इन्स्टेन्स वेरिएबल्स रूपेण जातम्। अत्र ऑर्गेनाइजेशन अपि च टोटल काउंट इति द्वे वेरिएबल्स संपूर्ण क्लास मध्ये सामान्यं वर्तते, अतः ते स्टैटिक वेरिएबल्स इति स्वीक्रियते। अतः स्टूडेंट एनरोल क्लास इत्यस्य प्रातिनिध्याय अधस्तन कोड टङ्कयन्तु। अवलोक्यतां यत् द्वे स्टैटिक वेरिएबल्स तः नाम्ना काउंट अपि च ORG नेम तथा च ORG नेम इति इदमेकं स्टैटिक कांस्टेंट नास्ति, परन्तु इदमेकं सामान्यं स्टैटिक वेरिएबल वर्तते। स्टैटिक वेरिएबल ORG नेम इति इदं IIT बॉम्बे इति इनिशियलाइज जातम्। अधुना सोर्स उपरि नुत्वा जनरेट कंस्ट्रक्टर यूजिंग फील्ड्स इति इदं चिन्वन्तु। रचिते कोड मध्ये सुपर कीवर्ड इति इदं निष्कासयन्तु। कंस्ट्रक्टर इत्यस्य अन्तः काउंट प्लस प्लस सेमीकोलन इति टङ्कयन्तु। अनेन काउंट इत्यस्य मूल्यं प्रतिवारं ऑब्जेक्ट रचनाकाले अधिकं जायते। वयम् अधुना क्लास इत्यस्मै वेरिएबल्स इत्येतेषां मूल्यमुद्रापणाय शो डेटा नाम्नः मेथड संयोजयाम। अतः पब्लिक वॉइड शो डेटा इति टङ्कयन्तु। ब्रैकेट अन्तः अधस्तन कोड टङ्कयन्तु येन आईडी नेम तथा ऑर्गेनाइजेशन नेम इत्येतेषां मूल्यानि मुद्राप्यन्ते। वयम् अधुना सेट ORG नेम नाम्नः स्टैटिक मेथड संयोजयाम। अधस्तन कोड टङ्कयन्तु। अत्र दर्शितं सेट ORG नेम मेथड इतीदमेकं स्टैटिक मेथड वर्तते यत् ORG नेम इत्यस्य मूल्यं परिवर्तयितुं शक्नोति। यत् किमपि मेथड स्टैटिक वेरिएबल्स इत्येतेषां निर्वहणार्थं वर्तते तत् स्टैटिक मेथड इति कथ्यते। वयम् अधुना इन्स्टेन्स मेथड अपि च स्टैटिक मेथड अनयोः अन्तरं जानाम। इन्स्टेन्स मेथड्स इति मानि स्टैटिक वेरिएबल्स इति मानि एक्सेस कर्तुं शक्नोति, परन्तु एकं स्टैटिक मेथड केवलं स्टैटिक वेरिएबल्स इति मानि एक्सेस कर्तुं परिवर्तयितुं च शक्नोति। इन्स्टेन्स मेथड्स इति मानि एकेन ऑब्जेक्ट द्वारा इन्वोक जायन्ते, परन्तु एकं स्टैटिक मेथड इति इदं ऑब्जेक्ट रचनां विना इन्वोक भवितुम् अर्हति। वयं स्टैटिक मेथड्स इत्यस्य अन्तः दिस तथा सुपर कीवर्ड उपयोक्तुं न शक्नुमः, यतो हि इमानि कीवर्ड्स उद्दिष्टस्य क्लास इत्यस्य इन्स्टेन्स इत्यस्मै रेफर जायन्ते। स्टैटिक कॉन्टेक्स्ट मध्ये एकस्य क्लास इत्यस्य इन्स्टेन्स इत्यस्मै रेफर कर्तुं न शक्नुमः। इन्स्टेन्स वेरिएबल इति इदं स्टैटिक मेथड मध्ये साक्षात् एक्सेस क्रियते चेत् किं भविष्यति इति पश्याम। अतः आईडी इक्वल टू न्यू आईडी सेमिकोलन इति टङ्कयन्तु। एक्लिप्स दोषं दर्शयति। इदं वदन्नस्ति यत् एकं इन्स्टेन्स वेरिएबल स्टैटिक मेथड मध्ये साक्षात् उपयोक्तुं नार्हति इति, अतः इमां पंक्तिं कमेंट कृत्वा अग्रे गच्छामः। वयम् अधुना शो ORG डेटा नाम्नः स्टैटिक मेथड संयोजयाम। इमानि स्टेटमेंट्स ORG नेम तथा काउंट अनयोः मूल्यं मुद्रापयन्ति। अधुना डिफॉल्ट पैकेज उपरि राइट क्लिक कृत्वा न्यू क्लास नुत्वा पश्चात् नाम डेमो इति टङ्कयन्तु। अस्मिन् क्लास मध्ये वयं मेन मेथड प्राप्नुमः। अतः मेन इति टङ्कयित्वा मेन मेथड निर्मातुं कंट्रोल स्पेस च नुदन्तु। वयं स्टूडेंट एनरोल क्लास इत्यस्य कानिचन ऑब्जेक्ट्स विद्यार्थिनां नामांकनस्य प्रातिनिध्याय रचयाम।
अतः S1, S2 तथा S3 इति त्रीणि ऑब्जेक्ट्स रचयितुं अधस्तन कोड टङ्कयन्तु। अधुना वयं शो डेटा मेथड इति इदं नामांकनस्य विवरणानि मुद्रापयितुं इन्वोक कुर्मः। S1, S2 अपि च S3 मध्ये शो डेटा मेथड इत्यस्य इन्वोक करणाय अधस्तन कोड टङ्कयन्तु। ORG नेम तथा काउंट अनयोः मूल्यानि मुद्रापयितुं शो ORG डेटा मेथड इति इदं इन्वोक कुर्मः। यतः इदमेकं स्टैटिक मेथड वर्तते, वयं क्लास नाम उपयुज्य इदं साक्षात् इन्वोक कर्तुं शक्नुमः। तत्कर्तुं अधस्तन कोड टङ्कयन्तु। वयम् अधुना डेमो प्रोग्राम प्रति गच्छामः। भवन्तः पश्यन्ति यत् S1 इत्यस्मै सम्बद्धानि वेरियेबल्स् अर्थात् IT101 आदिल् तथा IIT बम्बई च मुद्राप्यन्ते, तथैव S2 तथा S3 इत्याभ्यां सम्बद्धानि मूल्यानि च मुद्राप्यन्ते। पश्यतां यत् ORG नेम् इत्यस्य मूल्यम् अर्थात् IIT बम्बई इतीदं S1, S2 तथा S3 इत्येतेषु सामान्यं वर्तते। ORG नेम् तथा काउंट इत्येते प्रत्येकतया स्टैटिक मेथड शो ORG डेटा द्वारा मुद्रापिते। पश्यतां यत् ऑर्गनाइजेशन नेम् इतीदं IIT बम्बई इति मुद्राप्यते। स्टूडेंट्स एनरोल्ड इत्यस्य संख्या 3 इति मुद्राप्यते, यतः अस्माभिः 3 ऑब्जेक्ट्स रचितानि। एकम स्टैटिक मेथड इतीदं क्लास इत्यस्य नामना साक्षात् इन्वोक भवितुं शक्नोति। वयम् अधुना सेट ORG नेम नामना स्टैटिक मेथड इन्वोक कुर्मः। अतः वयम् ऑर्गनाइजेशन नेम इतीदं IIT बम्बई तः IIT मुंबई इति परिवर्तयामः। अधस्तन कोड टङ्कयन्तु। अधुना पुनरेकवारं शो डेटा मेथड इतीदं S1, S2 तथा S3 इत्यस्मिन् इन्वोक कुर्मः। तदर्थं अधस्तन कोड पुनरेकवारं टङ्कयन्तु। पुनरेकवारं शो ORG डेटा मेथड इतीदं ORG नेम तथा काउंट अनयोः मूल्यं मुद्रापयितुं इन्वोक कुर्मः। तत्कर्तुं अधस्तन कोड टङ्कयन्तु। पुनरधुना डेमो प्रोग्राम इतीदं रन कुर्मः। पश्यामः यत् ऑर्गनाइजेशन नेम इतीदं IIT मुंबई इत्यस्मै परिवर्तितम् इति। पुनः स्लाइड्स प्रति आगच्छामः। ऑब्जेक्ट रेफरेंस इति मानि स्टैटिक मेथड इत्यस्मै पास कर्तुं शक्नुमः। एवं एकम स्टैटिक मेथड इतीदं एकस्य ऑब्जेक्ट इत्यस्य इंस्टेंस वेरिएबल्स इतीदं एक्सेस कर्तुं शक्नोति। अस्माकं कोड मध्ये प्रयतामहे। एक्लिप्स प्रति गत्वा स्टूडेंट एनरोल क्लास नुदन्तु। अधुना सेट ORG नेम मेथड मध्ये अन्यमेकं आर्ग्युमेंट इतीदं स्टूडेंट एनरोल क्लास इत्यस्य ऑब्जेक्ट रूपेण पास कुर्मः। अतः स्ट्रिंग ORG इत्यस्य अनन्तरं कॉमा स्टूडेंट एनरोल S इति टङ्कयन्तु। अधुना अस्मिन् मेथड मध्ये ID इक्वल टू न्यू ID इतीदं अनकमेंट कुर्वन्तु, अपि च ID इत्यस्य स्थाने S.ID इति टङ्कयन्तु। अधुना डेमो क्लास प्रति गच्छन्तु। अधुना फंक्शन कॉल इतीदं सेट ORG नेम मेथड इत्यस्मै स्टूडेंट एनरोल ऑब्जेक्ट S1 इत्यस्य पास करणेन परिवर्तयामः। अतोत्र IIT मुंबई इत्यस्य अनन्तरं कॉमा S1 इति टङ्कयन्तु। अधुना पुनः डेमो प्रोग्राम प्रति आगच्छन्तु। पश्यामः यत् S1 इत्यस्मै ID इत्यस्य मूल्यं न्यू ID इति परिवर्तितम्। सारं पश्यामः पाठेऽस्मिन् वयम् स्टैटिक मेथड नाम किम्, अपि च कदा इदम् उपयुज्यते, कथं स्टैटिक मेथड्स तथा इंस्टेंस मेथड्स अनयोः भेदज्ञानं भवेत्, कथं स्टैटिक मेथड्स इत्यस्य रचना इन्वोक करणञ्च इति मानि ज्ञातवन्तः। इदं पाठनियोजनं स्टैटिक वेरिएबल पाठस्य नियोजनस्य अनुवर्तनम् अस्ति, अतः दृढीकुर्वन्तु यत् भवन्तः स्टैटिक वेरिएबल इति पाठनियोजनं समापितवन्तः इति। अतः अत्र केवलं परिवर्तनानि उल्लिखामः। वयमत्र स्टेटस इत्यस्य प्रातिनिध्याय वेरिएबल प्राप्तवन्तः। इदं कार्यानं सर्विस कर्तुं इन वर्तते वा, सर्विस भूत्वा आउट वर्तते वा इति दर्शयति। सर्विस जाते सति नंबर ऑफ कार्स आउट दर्शयितुं अन्यं वेरिएबल प्राप्तवन्तः स्मः। सर्विस कार्सी नामनः मेथड इतीदं डिफाइन कुर्वन्तु, येन स्थितिः आउट इति नवीक्रियते। तदनुगुण्येन इमानि मूल्यानि अधो निर्दिष्टेभ्यः परिवर्तयति। सर्विस कर्तुं नंबर ऑफ कार्स इन सर्विस भूत्वा नंबर ऑफ कार्स आउट कार्यानस्य विवरणानि मुद्रापयितुं शो मेथड इतीदं डिफाइन करोतु। पूर्ववत् अधो निर्दिष्टानि अस्माभिः करणीयानि। जानन्तु यत् अस्माभिः स्टैटिक मेथड इतीदं यथापेक्षितं डिफाइन तथा आइडेंटिफाई करणीयम्। एकं डेमो क्लास रचयन्तु। मेन मेथड मध्ये कार सर्विस इत्यस्य कानिचन ऑब्जेक्ट्स रचयन्तु, तेषु कुत्रचित् सर्विस मेथड इतीदं इन्वोक कुर्वन्तु। सर्वाणि ऑब्जेक्ट्स उपयुज्य शो मेथड इतीदं इन्वोक कुर्वन्तु, फलितपरीक्षणं कुर्वन्तु। स्पोकन ट्यूटोरियल विषये अधिकविवरणं प्राप्तुं लिंक मध्यस्थं चलच्चित्रं पश्यन्तु, अवचित्यापि द्रष्टुं शक्यते तत्।
स्पोकन ट्यूटोरियल प्रकल्पगणः कार्यशालां चालयति अपि च अन्तर्जालीय परीक्षायां उत्तीर्णेभ्यः प्रमाणपत्रञ्च यच्छति। अधिकविवरणं प्राप्तुम् अधस्तनपर्चन्ये लिखन्तु। स्पोकन ट्यूटोरियल प्रकल्पः राष्ट्रिय साक्षरता मिशन ICT MHRD द्वारा भारत सर्वकारस्य अनुदानं प्राप्तवान् अस्ति। अधिकविवरणार्थम् अधस्तन लिंक पश्यन्तु। पाठस्य योगदानं डिपार्टमेंट ऑफ इन्फॉर्मेशन टेक्नोलॉजी अमल ज्योति कॉलेज ऑफ इंजीनियरिंग द्वारा कृतम्। अनुवादकः प्रवाचकश्च श्री नवीन भट्टः उप्पिनपट्टणम्। धन्यवादाः।